ज्वलन्ते दत्तां दर्पयन्ति पद्मे स्थितां पद्मवर्णां तामिहो भवये श्रियां चन्द्रां प्रभासां यशसां ज्वलन्ति श्रियं लोके देवजुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये आलक्ष्मीर्मे नश्यतां पावनोमि आदित्यवर्णे तपसो विजातो वनस्पतिस्तव रक्षो कपिलवः तस्य फलानि तपसा रुदन्तु मायान्तरायाश्च मह्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिश्चामणिनासः आविर्भूतो सुराष्ट्रेऽस्मिन् कीर्तिं मध्यं ददातु मे श्रुतपिपासां बलां ज्येष्ठाम् अलक्ष्मीं नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्णोद मे गृहात् गन्धद्वारां दुरादर्शां नित्यपुष्टां करिष्यणि